परमेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः वासुदेव शाश्वत अभियान वसई निर्मित भीमरूपी महारुद्रा वज्र हनुमान मारुति वनारी अंजनी सूता रामदूता प्रबञ्जना महाबली प्राणदाता सकला ऊठवी बले सौख्यकारी दुःखहारी दूतवैष्णवगायका गीहानाथा हरिरूपा सुन्दरा जगदन्तरा पातालदेवता हन्ता भव्यसिन्धुरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका प्रजाङ्ग्रे उचली बाहो आवेशे लोटला पुडे कालाग्नि काळरुद्राग्नि देखता कापती भये ब्रह्माण्डे मायिली नेणो आवळे नेत्राग्नी चालिया ज्वाला ताठिल्या बले उच्छते मुरडिले माथा किरटी कुण्डले वरी सोटी किङ्किलिनागरा थकारे पर्वता ऐसा नेटका सडपातळु चपलाङ्गे महाविद्युल्लते परि कोटि च कोटि उड्डाणे झेवावे उत्तरे कडे मन्दाद्री सारिखादृ नेला मनासी टाकिले मागे मानोगी गति अनुपासोनि ब्रह्माण्डा ए वढा होत जातसे तया सी तु कोठे मेरुमन् बारधाुटे ब्रह्माण्डा भोवते वेडे वज्रपुच्छे करूषके तयासी तुलना कैची ब्रह्माण्डी पाहता नसे आरक्त देखिले डोळा ग्रासिले सूर्यमण्डला वाढता वाढता वाढे भेदिले शून्यमण्डला धनधान्य पशुवृद्धि पुत्रपौत्र पावती रूप पावतीरूपविद्यादि स्तोत्रपाठे करोमिया भूतप्रेतसमन्दादि रोगव्याधि समस्तै नासति तूटति चिन्ता आनन्दे भीमदर्शने हे धरा पंधरा लाभलीशोभलीबरी दृढदेहो निसन्देहो गुणे रामदासी अग्रगणु कपिकुलासीमण्डलू रामरूपी अन्तरात्मा दर्शने दोषना सती इति श्रीरामदासकृतम् सङ्कटनिरसनम् मारुतिस्तोत्रम् सम्पूर्णम्